अथ श्री रामरक्षा स्तोत्रम्। इदं पवित्रं परमं भक्तानां वल्लभं सदा ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच। शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसी पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं। पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदां। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीं। वसिष्ठेन इदं प्रोक्तं गुरवे विष्णुरूपिणे। ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह। क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच। शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसी पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं। पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदाम्। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत्। विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीम्। वसिष्ठेन इदं प्रोक्तं गुरवे विष्णुरूपिणे। ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह। सुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा। ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः। सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच। शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः। श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसि पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं। पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदाम्। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत्। विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीम्। वसिष्ठेन इदं प्रोक्तं गुरवे विष्णुरूपिणे। ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह। सुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा। ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच। शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसि पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदां। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीं। वसिष्ठेनैदं प्रोक्तं गुरवे विष्णुरूपिणे। ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह। क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा। ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच। शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसि पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदाम्। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीम्। वसिष्ठेनैदं प्रोक्तं गुरवे विष्णुरूपिणे ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसी पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदाम्। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीम्। वसिष्ठेनैदं प्रोक्तं गुरवे विष्णुरूपिणे ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसि पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः करौ पातु दाशरथिः पादौ मे विश्वरूपधृक् चक्षुषी पातु वै देव सीतापतिरनुत्तमः शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः अनन्तः सर्वदा पातु शरीरं विश्वनायकः जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः राघवः पातु मे दन्तान् केशान् रक्षतु केशवः शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक् एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदां रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीं। वसिष्ठेन इदं प्रोक्तं गुरवे विष्णुरूपिणे ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति नारदेन तु भूर्लोके प्रापितं सुजनेष्विह क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा ध्येयं हि दासभावेन भक्तिभावेन चेतसा परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसि पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः करौ पातु दाशरथिः पादौ मे विश्वरूपधृक् चक्षुषी पातु वै देव सीतापतिरनुत्तमः शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः अनन्तः सर्वदा पातु शरीरं विश्वनायकः जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः राघवः पातु मे दन्तान् केशान् रक्षतु केशवः शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक् एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदां। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीम्। वसिष्ठेनैदं प्रोक्तं गुरवे विष्णुरूपिणे ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच। शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसी पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदाम्। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीम्। वसिष्ठेनैदं प्रोक्तं गुरवे विष्णुरूपिणे ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच। शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसि पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदां। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीं। वसिष्ठेन इदं प्रोक्तं गुरवे विष्णुरूपिणे। ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह। क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः। इदं पवित्रं परमं भक्तानां वल्लभं सदा। ध्येयं हि दासभावेन भक्तिभावेन चेतसा। परं सहस्रनामाख्यं ये पठन्ति मनीषिणः सर्वपापविनिर्मुक्ताः ते यान्ति हरिसन्निधौ। महादेव उवाच। शृणु देवि प्रवक्ष्यामि माहात्म्यं केशवस्य तु। ये शृण्वन्ति नरश्रेष्ठाः ते पुण्यः पुण्यरूपिणः। ॐ रामरक्षा स्तोत्रस्य श्रीमहर्षिर्विश्वामित्रऋषिः श्रीरामो देवता अनुष्टुप् छन्दः। श्रीविष्णुप्रीत्यर्थे जपे विनियोगः। अतसि पुष्पसङ्कासं पीतवाससमच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामः श्रीकण्ठः कण्ठमेव च। नाभिं पातु मखत्राता कटिं मे विश्वरक्षकः। करौ पातु दाशरथिः पादौ मे विश्वरूपधृक्। चक्षुषी पातु वै देव सीतापतिरनुत्तमः। शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः। पार्श्वयोस्तु सुरत्राता कालकोटिदुरासदः। अनन्तः सर्वदा पातु शरीरं विश्वनायकः। जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः। राघवः पातु मे दन्तान् केशान् रक्षतु केशवः। शक्तिनी पातु मे दत्त विजयो नाम विश्वसृक्। एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुः सुखी विद्वान् लभते दिव्यसम्पदां। रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी। रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीं। वसिष्ठेन इदं प्रोक्तं। गुरवे विष्णुरूपिणे। ततो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति। नारदेन तु भूर्लोके प्रापितं सुजनेष्विह। क्षुप्त्वा वाथ गृहे वापि मार्गे गच्छेत् एव वा। ये पठन्ति नरश्रेष्ठः ते नरः पुण्यभागिनः।